प्रिय शिक्षार्थियों, नमस्कार। राष्ट्रीय मुक्त विद्यालय शिक्षा संस्थान NIOS के स्टूडियो में आप सबका हार्दिक स्वागत एवं अभिनंदन है। शिक्षार्थियों, माध्यमिक कक्षा पाठ्यक्रम के अंतर्गत संस्कृत व्याकरण पुस्तक जो आप सबको पढ़ना है, उस पुस्तक में पाठ 5 के अंतर्गत परिभाषा प्रकरणम यह विषय को लेकर के मैं डॉक्टर नंदन कुमार तिवारी उत्तराखंड मुक्त विश्वविद्यालय हल्द्वानी से आप सबके लिए समुपस्थित हूँ। शिक्षार्थियों, अब तक आपने व्याकरण शास्त्र का परिचय और उसके संज्ञा के अलग अलग विविध रूपों को संज्ञा प्रकरणम के अंतर्गत अध्ययन कर लिया है। अब आप परिभाषा प्रकरणम को यहाँ पे समझेंगे, उसके बारे में जानकारी प्राप्त करेंगे। शिक्षार्थियों, परिभाषा की परिभाषा क्या है और उसके उदाहरण के माध्यम से हम कैसे समझ सकते हैं और सूत्रों के प्रकार कितने हैं, उसमें से एक जो परिभाषा है वह कैसे व्याकरण में उपयोगी हो सकता है ना, उसका कार्य क्या है, यह सभी विषयों को लेकर के आज मैं आपके सामने उपस्थित हूँ। तो सर्वप्रथमम का नाम परिभाषा प्रश्नमिदं विचार्यते तर्हि यत सूत्रम अनियमे नियमं करोति तत्सूत्रम परिभाषा सूत्रम इति कथ्यते। यत्र यत्र अनियमः भवति तत्र तत्र नियमं करोति परिभाषा सूत्रम। अतएव परितः सर्वतो व्यापृतां भाषां परिभाषां प्रचक्षते। परितो भाषते यासा परिभाषा प्रकृतिता। सूत्राणां संज्ञादि जे षट् प्रकाराः सन्ति तेषाम् एकं परिभाषा अस्ति। उदाहरणार्थम नश्च इति एकं सूत्रम, नः इति पंचमी विभक्त्यन्तरं रूपम, धुट् इति प्रथमान्तं, सस्य इति षष्ठ्यन्तं पदं च अनुवर्तते। तदा नकारात् सस्य धुट् वा इति सूत्रस्यार्थः अत्र स्वाभाविकः प्रश्नः उदेति। यत् नकारात् पूर्वस्य वा सस्य धुट् विधेयः इति अत्र अनियमः उत्पन्नः। अधुना तस्माद् इत्युत्तरस्य इति परिभाषा सूत्रम नियमं करोति यत् पंचमी निर्देशः अस्ति चेत् तस्मात् परस्य एवं कार्यं कर्तव्यम् इति। अतः अर्थः भवति यत् नकारात् परस्य सस्य धुट् वा इति सूत्रस्यार्थः। अतः तस्मात् इत्युत्तरस्य इति सूत्रम परिभाषा सूत्रम। अग्रे अष्टाध्याय्यां पाणिनिमुनिना साक्षात् 37 परिभाषाः उल्लिखिताः। 37 नाम 36। अन्याः परिभाषाः आचार्यस्य पाणिनेः व्यवहारात् सिद्ध्यन्ति। काश्चन परिभाषाः लौकिक व्यवहारात् सिद्ध्यन्ति। वस्तुतः शब्दे विशिष्टक्रमेण विद्यमानः वर्णानां समुदायः शब्दस्य स्वरूपं भवति। यत् पदम् एकम् अलम् समर्पयति बोधयति तत्पदम् अलम समर्पकम अथवा अलबोधकम। यत्पदम अल समुदायम समर्पयति बोध्यति तत्पदम अल समुदाय समर्पकम अथवा अल समुदाय बोधकम या विभक्ति पदे प्रयुक्ता भवति तत्पदम तद विभक्ति निर्दिष्टतम इति उच्यते। पदम पंचम्यंतम तर्हि तत्पंचमी निर्दिष्टम इति कथ्यते। सूत्रपाठे पाणिनिना पंचमी षष्ठी सप्तमी एतासां विभक्तीनां विशिष्टाः अर्थाः उक्ताः षष्ठी एव क्लिष्टा। षष्ठी एव क्लिष्टा जायते तत्र। अग्रे विधीयमानस्य स्वरूपम् अविधीयमानस्य स्वरूपं च कियन्मितम् अथ च प्रतिपाद्यताम्। विधीयमानस्य स्वरूपं किम्? तर्हि यः विधीयते तस्य परिभाषा प्रकरणोपयोगी स्वरूपम् अत्र उच्यते। यत् कार्यं विधीयते तस्य एवं स्वरूपं भवति। एकाल एक वर्ण एकः वर्णः, अनेकाल वर्ण समुदायः। इंत् षित् टित् कित् मित् लोपः तत्रापि प्रत्ययः आदेशः आगमः लोपः इति चातुर्विधं विधीयमानस्य। विधीयमानस्य किम् अवगतम्? अग्रे अविधीयमानस्य स्वरूपम। यह अविधीयमानः तस्य परिभाषा प्रकरणोपयोगी स्वरूपम अत्र उच्यते। एकः स्थाने अर्थात तस्य अपसारणं भवति सः।
आगमी यत् शब्दस्वरूपम उद्दिश्य आगमः विधीयते तत् शब्दस्वरूपम तत् शब्दस्वरूपम प्रकारांतरेण एकः वर्णः एकाल एकाधिकः वर्णः अल समुदायः इति उच्यते। अग्रे एकम सूत्रम आद्यन्तौ टकितौ आद्यन्त टकितौ अस्य सूत्रस्य अर्थः किं? तर्हि टित्कितौ यस्य विहितौ तस्य आद्यन्ता अवयवौ स्तः। अस्य सूत्रस्य व्याख्या कियन्मितं? तर्हि इदं सूत्रम् अपि परिभाषा सूत्रम् आद्यन्तौ टिकतौ इति द्वे पदे अस्मिन् सूत्रे आदिः च अन्तः च इति आद्यन्तौ इति इतरेतर योगद्वन्द्व समासः। टः च कः च इति टकौ इति इतरेतर योगद्वन्द्व समासः। टः इत्यत्र टकारात् अकारः अन्यासेन उच्चारणाय अस्ति। इत च इति तौ इति एकशेषः। टकौ इति ययौ तौ टकितौ इति बहुव्रीहि समासः। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते इति नियमः। अर्थात् द्वन्द्वसमासस्य आदौ मध्ये अन्ते वा विद्यमानं द्वन्द्वसमासस्य अनङ्गभूतं पदं द्वन्द्वसमासे विद्यमानैः पदैः प्रत्येकम् अभिसंबध्यते अन्वेति इति। उदाहरणार्थम् आर्धधातुक स्येङ्गवलादेः अपि च भुवो उग लुङ्गि लटोः। अग्रे यत् सूत्रं मिदचोन्त्यात् अपरः मिदचोन्त्यात् परः। मिदचोन्त्यात् परः सूत्रस्य अर्थः किं? तर्हि अचां मध्ये यः अन्त्यः अच् तस्मात् परः मित् भवति किञ्चयं समुदायम् उद्दिश्य इति विहितः तस्य समुदायस्य अन्ता अवयवः भवति। परिभाषा सूत्रमिदम् अपि। अस्मिन् सूत्रे चत्वारि पदानि सन्ति। मित् अचः अन्त्यात् परः इति सूत्रगत पदच्छेदः। मित् इति प्रथमान्तं पदं। मकराः इत यस्य स मित् इति बहुव्रीहि समासः। समग्रायाम् अष्टाध्याय्यां यत्र कुत्रापि मित् विधीयते चेत् प्रकृत परिभाषायाः तत्र संचारः कर्तव्यः। स्थाने योगत्वस्य प्रत्यय अपरत्वस्य च इयं परिभाषा अपवादः अस्ति। अस्याः बाध्य सामान्य चिंता पक्षः अस्ति। अर्थात् मद विषये यद् यत् प्राप्तं तत् सर्वं मया बाध्यम् इति। अग्रे यत् सूत्रं षष्ठीय स्थाने योगा अलोन्तस्य च। एकं सूत्रं षष्ठीय स्थाने योगो अपरे च अलोन्तस्य। षष्ठीय स्थाने योग सूत्रस्य किं कियन्मितं भवति? तर्हि अनिर्धारित संबंध विशेषाया षष्ठी सा स्थाने योगा बुद्ध्या। इदं सूत्रमपि परिभाषा सूत्रम्। अस्मिन् सूत्रे षष्ठे स्थाने योगा इति पदद्वयम् अस्ति। षष्ठे प्रथमान्तं स्थानेन योगः अस्याः इति स्थाने योगः इति बहुव्रीहि समासः। स्थाने योगा इत्यत्र स्थाने इत्यस्य एकारः निपातनात् इति। षष्ठ्या अर्थः संबंधः। उदाहरणार्थम् इको यणचि। षष्ठे स्थाने योगाः यदि उदाहरणं जायन्ते तर्हि किं भवति? इको यणचि। अपि अग्रे सूत्रम् अलोन्त्यस्य स्थाने विधीयमानः आदेशः षष्ठ्या निर्दिष्टस्य अन्त्यस्य अलः स्थाने भवति। इदमपि परिभाषा सूत्रम्। सूत्रे पदद्वयम् अस्ति। अलः अन्त्यस्य इति सूत्रगत पदच्छेदः। अल इति प्रत्याहारः वर्णपर्यायः। अलः इति षष्ठ्यन्तं पदम्। अन्ते भवः अन्त्यः। अन्त्यस्य इति षष्ठ्यन्तं पदम्। अन्ते भवः अन्त्यः। अस्य उदाहरणं त्यादिनामः। त्यदादिनामः अस्य उदाहरणम्। अग्रे एकमपि सूत्रम् इत्यलं सूत्रम्। अथ च इदानीम् अस्य पाठस्य सारांशः कियन्मितं? तर्हि शब्दे विशिष्टक्रमेण विद्यमानः वर्णानां समुदायः शब्दस्य स्वरूपं भवति। यत्पदम् एकम् अलम समर्पयति बोधयति तत्पदम् अल समर्पकम् अथवा अल बोधकम्। यत्पदम् अल समुदायं समर्पयति बोध्यति तत्पदम्
अल समुदाय समर्पकम अथवा अल समुदाय बोधकम या विभक्ति पदे प्रयुक्ता भवति तत्पदम तद विभक्ति निर्दिष्टम इति उच्यते। यदि पदम पंचम्यंतम तर्हि तत् पंचमी निर्दिष्टम इति कथ्यते। षष्ठी निर्दिष्टम पदम अस्ति चेत विधीयमानस्य मुख्यम भागद्वयम भवति। तत्र तु प्रथमम आगमः आदेशः च द्वितीयम आदेशः अत्र विद्यते। टित् कित् मित् इति आगमः भवति। टित् कित् मित् इति आगमः भवति। अन्ये ये सन्ति ते आदेशाः भवन्ति। अयमेव अस्य पाठस्य सारांशाः विद्यन्ते। इस प्रकार से शिक्षार्थियों, आप सभी ने परिभाषा और उसके सूत्रों को जान लिया है और समझ लिया है। पुनः इसी के अगले भाग में हम उपस्थित होंगे। तब तक के लिए आप सभी को मेरा नमस्कार।